पुष्पांजली करायची। खाली बघ। हॅलो नमस्कार, कसे आहात सर्वजण। सर्वांना सर्वप्रथम श्री स्वामी समर्थ आणि ओम नमः शिवाय। आजचा जो व्हिडिओ आहे तो 2 ऑगस्टच्या दिवशी पार्थिव शिवलिंग पूजा केली होती आपण, त्याचा आहे। तर ह्या श्रावण महिन्यामध्ये आपण एखाद्या दिवशी तरी विशेष स्थितीला पार्थिव शिवलिंग पूजा करू शकतो। तर त्यासाठी हे जास्त महत्त्व हे शिवरात्रीचं आहे। तर त्या दिवशी साहित्य मी पूजेला काय काय घेतलं होतं ते तुम्हाला दाखवते। तर साहित्य इथे घेतलेले आहे, 2 जानव तयार करून घेतलेले आहेत, एक रवली घेतलेली आहे, एक 5 जे फळं आहेत गोड आपले ते घेतलेले आहेत पूजासाठी, धतुरा घेतलेला आहे त्याला आपण धोत्रा म्हणतो, आणि 2 तुपाचे दिवे तयार करून घेतलेले आहेत, भस्म घेतलेला आहे, काळे तीळ घेतलेले आहेत, 21 गहू घेतलेले आहेत, 5 कमळगट्टे घेतलेले आहेत, 21 मिरे घेतलेले आहेत आणि हा गुलाल आहे। तसेच वाटीमध्ये दही घेतलेला आहे आणि इथं साईडला 3 सुपाऱ्या ठेवलेल्या आहेत, लाल सुपाऱ्या पूजेच्या, आणि गोमूत्र घेतलेला आहे, थोडासा साखर घेतलेला आहे, विलायची घेतलेली आहे आणि हा सफेद कलरचा आबीर घेतलेला आहे, कापूर घेतलेला आहे, कुंकू घेतलेला आहे, 108 तांदूळ घेतलेले आहेत, लाल चंदन, पिवळं चंदन, मध थोडासा राहिलेला होता आणि हिच्यामध्ये काळा आबीर घेतलेला आहे तो म्हणजे बुका आहे, आणि ह्याच्यामध्ये 108 तांदूळ आणि खाली अगरबत्ती आहे, धूप आहे, तसेच कुंकू सुद्धा घेतलेला आहे। आजची जी पूजा आहे ती खूप मोठी आहे, 2 ऑगस्टच्या दिवशी मी केलेली, तर त्यासाठी कुंकू सुद्धा घेतलेला आहे। नसता महादेवाच्या पूजेमध्ये जास्त करून कुंकू नसतं। हा बेल घेतलेला आहे, बेलाचे 7 पानं सांगितलेले आहेत, एक पान जे आहे त्याच्यावरती आपल्याला शिवलिंग बनवायचं आहे। 7 नागवेलीचे पानं घेतलेले आहेत, 7 गुलाबाचे फुलं घेतलेले आहेत आणि 7 साधे फुलं घेतलेले आहेत। पण फुलं भरपूर लागतात ह्या पूजेला। आणि गॅसपाशी एक तांब्या भरून ठेवलेला आहे, त्या तांब्या भरून जो ठेवलेला आहे त्यावरती मी काय केलेलं आहे, एक तांदूळ टाकलेला आहे आणि दुसरं जी पाणी घेतलेलं आहे ते पूजेसाठी आपण दुसरा एक कलस भरून घेतलेला आहे, त्यामध्ये ह्यातलं पाणी टाकलेलं आहे जे की आपण किचनमध्ये भरून ठेवलेलं आहे ते, आणि ही माती आहे, ह्या मातीमध्ये आपण भस्म टाकलेलं आहे, गोमूत्र टाकलेलं आहे, थोडंसं दूध टाकायचं आहे आणि शिवलिंग बनवायच्या अगोदर थोडीशी मिक्स करून घ्यायची आहे। शिवलिंग ह्यावेळेस बनवताना मला खूप परेशान केलं यानं, कारण मी दरवेळेस बनवते ना ते पटकन होऊन जातं, पण ही चिकन माती होती, एकदम गोळा बनवला की त्याचा निबर होत होता, त्यासाठी ते एवढं जसं पाहिजे तसं पटकन होत नव्हतं। खूप वेळेस ट्राय केलं मी ह्याला, एकदा दोनदा मोडलंसुद्धा माझ्याकडून हे, तर मी काय केलेलं आहे म्हणजे त्याचा आकारच पटकन बसत नव्हता मला। तर ह्याची घडमोड करून मी बऱ्याच 2-3 वेळेस ह्याला ट्राय केलेला आहे आणि हे अशा प्रकारचं शिवलिंग तयार करून मी बेलपत्रावरती एका आपल्या पूजेच्या थाटीमध्ये ठेवलेलं आहे आणि ते तयार झालेले आहे पूजेसाठी। म्हटलं पूजा छान करायची तर आपण पण थोडंसं तयार झालं पाहिजे। तर वेळ झालेला होता कारण 7 वाजता आपल्याला पूजा ही मांडायची होती, तर 7च्या अगोदर सर्व तयारी करायची होती, 5च मिनिट बाकी होते, त्यासाठी ही रांगोळी मी 5 बोटाने पटपट काढून घेतलेली आहे। नसता छोटीशी बारीक रांगोळी काढायला जरा वेळ जातो, तर त्यासाठी मग मी पटकन व्हावा म्हणून 5 बोटाने पटपट रांगोळी काढून घेतली आणि त्याच्यामध्ये वेडेवाकडे कलर टाकलेले आहेत। कलरसुद्धा एवढे असे मन लावून व्यवस्थित कोरून असे भरलेले नाही आहेत, फक्त पटपट टाकलेले आहेत। आणि सर्व पूजेचं साहित्य आपलं शिवलिंग, जे दिवे वगैरे आहेत ते सर्व घेऊन मी इथं पूजेला बसलेले आहे। तर इथे पूजेला बसण्या अगोदर गौरी गणपती म्हणून हे करतात, तर गौरीची सुद्धा पूजा इथं केली जाते। आणि ज्या सुपाऱ्या आहेत त्या पाण्यामध्ये सोडलेल्या आहेत, त्यांनी जसे मंत्र म्हटले आहेत त्या पद्धतीनं, आणि गंधफूल अक्षता सोडलेले आहेत, संकल्पसुद्धा केलेला आहे। हे ऑनलाईन चालू होण्याच्या अगोदर कळालंच नव्हतं की म्हणजे पटकन ऑनलाईन चालू झालेलं आहे, असं वाटलं की गणपतीचीच पूजा करून घेतलेली आहे, कारण आपण सर्वप्रथम गणेशाची पूजा करतो। तर इथं काय केलेलं आहे, 5-6 वेळेस, एक वेळेस गौरीचं, एक वेळेस गणपतीचं, एक वेळेस धरणी मातेचं, एक वेळेस गंगाचं, असं 4-5 वेळेस आव्हान केलेलं आहे। आणि पाण्यालासुद्धा एक मंत्र म्हटलेला आहे। तसेच सर्व जी आपण 5 नद्यांचं पाणी म्हणतो ना, तसं ते 5 गंगांना आव्हान केलेलं आहे त्यांनी। आणि तसं त्या पाण्यालासुद्धा आपण हात लावून मंत्र म्हणायचे आहेत। आणि 5-6 वेळेस आपल्याला फूल गंध अक्षता घेऊन ते आपल्याला त्या तामणामध्ये सोडायचं आहे। तर इथे मी काय केलेलं आहे, गणपती बाप्पाचा अभिषेक करून घेतलेला आहे। हाथ जोड़ लीजिए, हाथ जोड़ करके गंगा पते नमः मंत्र का स्मरण करें। ओम सोमकश्चैकदन्तश्च कपिलो वरकर्णकः लंबोदरश्च विघ्नो विघ्ननाथो विनायकः ओम रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि या पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य जायते सुकलां वरदं देवं सतिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अभीष्टनाथ सिद्ध्यर्थं पूजितोऽय सदासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोऽस्तुते। सर्वदा सर्वकार्येषु नास्त्यतेषां मङ्गलम् येषां हृदयस्थो भगवान् मङ्गलाय तनोहरि। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपति तैर्गृहं स्मरामि। तावस्तेषां जयस्तेषां मुदस्तेषां पराजयः येषामिन्द्रियश्यामो हृदयस्थो जनार्दनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीदेवभगवतीर्गृहागीतमतिरमः। अनन्याश्चन्ते यन्तो मा ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। विपदे सकलकल्याणं भाजनं यत्र जायते पूर्वं समयं नित्यं भजामि शरणं हरिं। सर्वे प्रारम्भकार्येषु त्रयस्ते भुवनेश्वरः देवादिसन्तु नासिद्धिं ब्रह्मोषान जनार्दनः। विश्वेशं माधवं दुर्निं दण्डपाणिं च भैरवं वन्दे काशीं महागङ्गा भवानी मणिकर्णिका। वक्रतुण्डमहाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुं भानौ ब्रह्मा विष्णु महेश्वरः सरस्वती प्रणम्यादौ सर्वकार्यार्थ सिद्धये। तीक्ष्णदंश महाकाय कलपाणधरणो भव भैरवाय नमस्तुभ्यं मनोज्ञां दातुमर्हसि। अंजनी संकल्प लीजिएगा हाथ में अक्षत पुष्प द्रव्य दक्षिणा ओम सुपारी 3 आचमनी जल सीधे हाथ में रखिएगा। एक बार ओम, 3 बार विष्णु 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 भगवान नाम उच्चारण करेंगे। ओम तत्र विष्णुस्तथा वारो नक्षत्रं विष्णुरेव च योगश्चकरणं विष्णु सर्वं विष्णुमयं जगत्। ओम विष्णुर विष्णुर विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञाः प्रवर्तमानस्य श्री ब्राह्मणोन्नी द्वितीय प्रार्धे श्री श्वेतवाराहि कल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे युगे कलियुगे कलिप्रथमचरणे भूर्लोके जम्बूद्वीपे भरतवर्षे भरतखण्डे आर्यावर्तैकदेशान्तर्गतो ब्रह्मवर्तैकदेशे छत्तीसगढप्रदेशे राजनन्दगांव नामनी नगरेः श्रीमन् नृपति वीरविक्रमादित्य समयतः द्विसहस्रोपरि एकाशीति संख्या परिमिते प्रवर्तमान संवत्सरे प्रभवादि षष्ठी संवत्सराणां मध्ये पिङ्गलनाम संवत्सरे श्री सूर्ये दक्षिणायनेः वर्षा ऋतौ श्रावणमासेः शुभेः कृष्णे पक्ष अद्य उपरान्ते पुनर्वसु नामनी नक्षत्रे हर्ष उपरान्तगतेन वज्रनामनी योगे फणज उपरान्ते विष्णुनामने करणेः मिथुनराशिस्थिते श्रीचन्द्रे कर्कराशिस्थिते श्रीसूर्ये वृषराशिस्थिते देवगुरौ शेषेषु ग्रहेषु यथा यथा नाम राशि स्थान स्थितेषु सदसु एवं ग्रहगुणगणविशेषावशिष्टायां शोकुण्डतिथौ यजमानश्च गोत्रः। इथे आपलं नाम आणि गोत्र उच्चारण करायचं आहे आपल्याला, कारण प्रत्येक पूजेला नाम आणि गोत्र जे आहे ते संकल्प करताना आपल्याला घ्यावंच लागतं। पुण्य फल प्राप्त्यर्थं मम ऐश्वर्यादि वृद्ध्यर्थं अप्राप्तलक्ष्मी प्राप्त्यर्थं प्राप्तलक्ष्म्याः चिरकाल संरक्षणार्थं सकल मन ईप्सित कामना संसिद्ध्यर्थं लोके वा सभायां राजद्वारे वा सर्वत्र यशो विजय लाभादि प्राप्त्यर्थं समस्त भय व्याधि जरा पीड़ा मृत्यु परिहार द्वारा आयु आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं तथा च मम जन्मराशि सकाशार्थी केचिद् विरुद्ध चतुर्थ अष्टम द्वादश स्थान स्थित क्रूर ग्रहस्तैः सूचितं सूचिस्य मानञ्च यत् सर्वारिष्ट सद्विनाश द्वारा तृतीये एकादश स्थान वच्छुभ फल प्राप्त्यर्थं पुत्र पौत्रादि संततिर विच्छिन्नम वृद्ध्यर्थम आदित्यादि नवग्रह अनुकूलता सिद्ध्यर्थं इंद्रादि दशदिक्पाल प्रसन्नता सिद्ध्यर्थम आदिदैविक आदिभौतिक आध्यात्मिक त्रिविध तापोप शमनार्थं धर्म अर्थ काम मोक्ष फल प्राप्त्यर्थं यथा ज्ञानं यथा मिलितोपचार द्रव्यैः पार्थवेश्वर रुद्रदेवता पूजनम अभिषेकम कर्महम करिष्ये। छोड़ दीजिएगा गणेश जी महाराज के चरणों में एक आचमनी जल रख लीजिएगा सीधे हाथ में। अनामिका उंगली उस कलश पात्र के जल से स्पर्श करें। 8 बार बम बरुणाय नमः मंत्र बम नमो नमः। अक्षत लीजिएगा सीधे हाथ में। साक्षी समर्पयामि। पुनः चावल फूल ले लीजिएगा हाथ में। अक्षत पुष्प लेकर के गंधाक्षत लेकर के गरुड़ घंटी शंकरनारायण भगवान का ध्यान करिएगा। ओम आगमार्थं देवानां गमनार्थं रक्षसां घंटानां प्रभुवीतो पश्चात् घंटां प्रपूजये। पुनः अक्षत पुष्प लीजिएगा हाथ में। गणेश जी महाराज माता गौरी जी का ध्यान, महाराज माता गौरी जी का ध्यान आह्वान करें। हरि ओम मायोम क्या करें? ओम मनोजूत जुगतामाजस्य बृहस्पतिजन्यमन्तनो दुर्गञ्जगो सत्वन्दधातो विश्वेदेवासयमादयन्ताम् ओम प्रतिष्ठा सुप्रतिष्ठिता वरदो भव। चार बार गणेश जी महाराज माता गौरी जी को स्नान कराइएगा। ओम भाद्योर भाद्यम समर्पयामि अस्योरकम समर्पयामि मुखे आचमनीयम समर्पयामि सर्वांगे स्नानीयम जलम समर्पयामि। को आपके पास में मोली नाड़ा तलावा रखा हुआ है, पहनाइएगा वस्त्र। ओम युवा सुभाषा परवीतयागा सौन्द्रयाधुरायमाण धीरा सह कवयन्ति साध्यो मनसा देवयन्तः। श्री गणेशाम्बिकाभ्यां नमः। वस्त्रो वस्त्रं समर्पयामि वस्त्रान्तेन आचमनीयं जलं समर्पयामि। एक बार जल छोड़ दीजिएगा। जलाचमनी करने के बाद में गणेश जी महाराज को यज्ञोपवीत धारण कराइएगा। ओम यज्ञोपवीतम परमं पवित्रं प्रजापतिर्यस्यैनं पुरस्तादायुष्मग्रं प्रतिमुञ्चुभ्रं यज्ञोपवीतं बलमस्तु तेजः। उपरान्तर्गतेन पुनराचमनीयं जलं समर्पयामि। पुनः एक आचमनी जल छोड़ दीजिएगा। इसके बाद में गणेश जी महाराज माता गौरी जी को चंदन लगाएं, कुमकुम लगाइएगा। ओम त्वां गंधर्वाय कनस्त्वामिन्द्र स्वां बृहस्पतिः त्वामोकदे सोमो राजा विद्वान् क्षमादमुच्यत। कुमकुमं कामनादिव्यं कामने काम संभवो कुमकुमेनार्चितो देवी ग्रहाण परमेश्वरी। अलंकरणार्थे अक्षतानं अक्षत चढ़ाइएगा गणेश जी महाराज माता गौरी जी के यहाँ। अक्षताय सुरश्रेष्ठ कुंकुमाक्ता सुशोभिता मया निवेदिता भक्ता ग्रहाण परमेश्वर। पुष्प अर्पित करें गणेश जी महाराज माता गौरी जी के लिए। ओम माल्यादीनि सुगंधिनि माल्यादीनि वैभ्रोमयातानि पुष्पाणि पूजा संप्रतिगृह्यताम्। श्री गणेशाम्बिकाभ्यां नमः। पुष्पं समर्पयामि। दुर्वांकुरान् दुर्वा का अंकुर गणेश जी महाराज के यहाँ पर अर्पित करें। ओम पत्राणि समर्पयामि। बिलपत्र चढ़ाइएगा। ओम नमो बिलविने च कवचने नमः परविने च महोदरे च महासुराय च नमः च नाना परिमल द्रव्यम अबीर गुलाल चढ़ाइएगा गणेश जी महाराज माता गौरी जी के यहाँ पर। ओम हिरव भोगैः प्रजेतिवा ओम जाया हिरं परिवादमानः सुगणं स्वागणानि सुमान् कुमान् कुमाकुं संपरिपातु सदा। नाना परिमल द्रव्यान्तेन सुगंध द्रव्यम इत्र चढ़ाइएगा। ओम त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। सुगंध द्रव्य। द्रव्यं समर्पयामि नमः। धूप दीप का दृश्य बताइएगा गणेश महाराज माता गौरी जी के यहाँ पर। ओम ब्राह्मणो समुखमासीत् बाहुराजन्यः कृतः धूप यात्राभ्यामि नमः। प्रत्यक्षकम दीपकम दर्शयामि हस्तौ प्रक्षालनम। हाथ लीजिएगा एक आचमन जल लेकर के गणेश जी महाराज माता गौरी जी को नैवेद्य का भोग लगाइएगा। ओम नाभ्यामासीदन्तरिक्षं कृष्णोऽन्त्योः समवर्ततापद्भ्यां भोमृशः श्रोत्रा तथा लोकान् श्री गणेशाम्बिकाभ्यां नमः। नैवेद्यं समर्पयामि। ग्रासमुद्रा प्रदर्शित करिएगा। ओम प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा। चार बार जलाचमनी करिएगा। ओम ब्रह्मणे नमः। मध्ये पाणिमुद्रा पुरुषणम प्रक्षालनम प्रक्षालनम आचमनीयं जलं समर्पयामि। करुणोर्ध्वं चंदनम। अपने हाथों की दोनों अनामिका उंगली में चंदन लगा करके गणेश महाराज माता को करें। ओम अगुं सुनाते अगुं सो प्रजलां बरुवावरो नृते सोमवतो भारसो अच्युतः। गणेश महाराज के लिए ऋतुफल पान अर्पित करिएगा। ऋतुफलं समर्पयामि नमः। ताम्बूलं समर्पयामि नमः। उपरांतर्गतेन मुखशुद्ध्यर्थे आचमनीयं जलं समर्पयामि। एक आचमनीय जल छोड़ दीजिएगा। द्रव्य दक्षिणा चढ़ाइएगा। ओम जदत्तं प्रादानं जपूतं जास दक्षिणाः सर्वं वैश्वकर्मणः स्वदेवेघ्नो ददत। श्री गणेशाम्बिकाभ्यां नमः। द्रव्य दक्षिणायां समर्पयामि। आराधक्याम एक चम्मच में जल लेकर के गणेश महाराज माता गौरी जी की आरती कर दीजिएगा। ओम कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे ओम भवानी सहितं नमामि। श्री गणेशाम्बिकाभ्यां नमः। जलेन आराधक्यं समर्पयामि। उपरांतर्गतेन हस्तौ प्रक्षालनं। हाथ धो लीजिएगा। मंत्र पुष्पांजलिं अक्षत पुष्प लीजिएगा। हरि ओम मा ओम जन्नेन जनमय चन्द्रदेवास्थानि धर्माणि धर्माण्यां सन्नाते हराकं महिमानः सचन्देन्द्र पूर्वे वन्ति देवा। ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो तन्नी प्रचोदयात्। ओम गणपतिकायै च विद्महे नमस्ते च धीमहि तन्नो गौरी प्रचोदयात्। ओम नाना सुगंध पुष्पाणि यथा भगवान् पुष्पाञ्जलिर्मया दत्तो नारायणं परमेश्वर। श्री गणेशाम्बिकाभ्यां नमः। मंत्र पुष्पांजलिं समर्पयामि। प्रदक्षिणा करिएगा। अपने ऊपर से दोनों हाथों को घुमाइएगा। ओम यानि इथे बसल्या बसल्या प्रदक्षिणा कशा करायच्या ते दाखवलेलं आहे त्यांनी। एक अशा हाताने फक्त हात जोडून आपल्याला ओवाळून घ्यायचं आहे, अशी प्रदक्षिणा करायची आहे। अक्षत पुष्प जल दुर्वा लेकर के गणेश महाराज के लिए विशेष प्रदान करें। ओम रक्ष रक्ष गणाध्यक्ष रक्ष त्रैलोक रक्षक भक्तानां भयंकर्ता त्राता भगवान् द्विमातृ सिन्धो वरदं वरं देहि वाञ्छितं वाञ्छितार्थद। ओम अनेन व्रतेन सफल अर्घेण फलदोस्तु वरदोस्तु सदा मम। श्री गणेशाम्बिकाभ्यां नमः। इथे आपली पूजा वगैरे झाली की आपल्याला जी पण आपल्याकडून क्षमा चूक वगैरे झाली असेल ते आपल्याला माफ करा म्हणून असं आपल्याला क्षमा याचना इथं करायच्या आहेत। सुख शांति समृद्धि सर्वकामना सिद्धि हितार्थाय पार्थिवेश्वर रुद्र देवता पूजनम अभिषेकम कर्महं करिष्ये। छोड़ दीजिएगा। पुनः सीधे हाथ में जल रखिएगा। ओम अस्य श्री सुपंचाक्षर मंत्रस्य वामदेव श्रीनष्टुप छन्दः श्री सदाशिवो देवता ओंकारो बीजं नमः शक्तिशिवाय इति कीलकं क्रियतां मम शाम्ब सदाशिव पार्थिवेश्वर प्रीत्यर्थे न्यासे पार्थिव लिंग पूजने अभिषेके च विनियोगः। छोड़ दीजिएगा। न्यास करिएगा। ओम वामदेव से नमः शिरसि। ओम अनुष्टुप छन्दसे नमः मुखे। सदाशिव देवताभ्यो नमः हृदि। आमबीजा नमः गुह्ये। हस्तौ प्रक्षाल्य। ओम ह्रीं शक्ते नमः पादयोः। हस्तौ प्रक्षालनम्। ओम कीलका नमः सर्वांगेषु। पुनः हस्ते जलमादाय पुनः जल रख लीजिएगा। ओम अस्य श्री प्राणप्रतिष्ठा मंत्रस्य ब्रह्म विष्णु रुद्रारस्यः ऋग्यजुः सामानि छन्दांसि क्रियामय वपुः प्राणाख्या देवता आं बीजं ह्रीं शक्तिः क्रोम कीलकं पार्थिवेश्वर रुद्रदेव प्राण प्रतिष्ठापने विनियोगः। छोड़ दीजिए भोलेनाथ के समीप। एक बिलपत्र रख लीजिएगा सीधे हाथ में। भगवान की शिवलिंग से आपको इस बिलपत्र को स्पर्श करना है। मन में भाव रखें कि भगवान भोलेनाथ स्वयं साक्षात परब्रह्म परमात्मा भूतेश्वर भोलेनाथ भगवान इस मिट्टी की पार्थिव शिवलिंग में आकर के विराजमान हो गए हैं और हमें उनके पूरे शरीर के दर्शन हो रहे हैं। इस बिलपत्र से दर्शन करते हुए भगवान के और इस बिलपत्र को शिवलिंग से स्पर्श कराते जाइएगा। ओम ब्रह्म विष्णु रुद्र शिवो नमः शिरसि। ओम ऋग्यजु साम छन्दोभ्यो नमः मुखे। ओम प्राणाख्य देवताभ्यो नमः गुह्ये। ओम आम बीजा नमः गुह्ये। ओम ह्रीं शक्ति नमः पादयोः। ओम क्रोम कीलका नमः सर्वांगेषु। पूरे शरीर से घुमा करके और उत्तर दिशा में जहाँ से जलाधारी का जल निकलता है वहाँ छोड़ दीजिएगा। सीधे हाथ में अक्षत लीजिएगा। भगवान के ऊपर दो दो अक्षत चढ़ाते जाएंगे। ओम आम ह्रीं क्रोम यं राम लं वं सं सं हं सः सोऽहं शिवस्य प्राणाय प्राणाः। ओम आम ह्रीं क्रोम यं राम लं वं सं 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 हं सः सोऽहं शिवस्य जीवः स्थिताः। ओम आम ह्रीं क्रोम यं राम लं वं सं सं हं सः सोऽहं शिवस्य सर्वेन्द्रियाणि वाङ्मनस्तक्चक्षुः श्रोत्रघ्राणजिह्वा प्राणपादपायुपस्थानीयः गत्वा सुखं चिरं तिष्ठन्तु स्वाहा। सब छोड़ दीजिएगा। तीन पुष्प लीजिएगा, बाएं हाथ में रखें। एक एक पुष्प जब हम आभायामि बोले जब चढ़ाते जाइएगा। ओम भूपुरुषं शाम्ब सदाशिव आवाहयामि। ओम भुवापुरुषं शाम्ब सदाशिव आवाहयामि। ओम स्वाहापुरुषं शाम्ब सदाशिव आवाहयामि। पुनः अक्षत पुष्प लीजिएगा। नंदीश्वर महाराज का ध्यान आवाहन करेंगे। ओम आयंगो प्रशिरक्रमे दशधन्मातरं पुरः पितरं च प्रियं स्वाहा। नंदीश्वराय नमः। ध्यानार्थे आवाहनार्थे आसनार्थे पूजनार्थे गंधाक्षपुष्पाणं समर्पयामि। पुनः अक्षत पुष्प लीजिएगा हाथ में। स्वामी कार्तिकेय महाराज का ध्यान आवाहन करें। ओम जलक्रन्दः प्रथमञ्जायमानुद्यं समुद्रातुवापुरी खातो तेन सवच्च हरिण सबाहु उपस्तुत्यं महि जातन्ते रमण्य। स्वामी कार्तिकेयाय नमः। ध्यानार्थे आवाहनार्थे आसनार्थे पूजनार्थे गंधाक्षपुष्पाणं समर्पयामि। पुनः अक्षत पुष्प लीजिएगा हाथ में। वीरभद्र भगवान का ध्यान आवाहन करेंगे। ओम मदंकरणे प्रणयाम देवा पदं सीमाक्षप्रजेभ्यः स्थिरे रंगे तुषुवां सुतनो महि देव हितं जदायो। वीरभद्राय नमः। ध्यानार्थे आवाहनार्थे पूजनार्थे प्रार्थनार्थे गंधाक्षपुष्पाणं समर्पयामि। पुनः अक्षत पुष्प लीजिएगा हाथ में। वीर भगवान का ध्यान आवाहन करिएगा। ओम मयपुं सोमकृते तव मनतनो गोकृतः प्रजावन्तः सदेमहि। ओम कुबेराय नमः। ध्यानार्थे आवाहनार्थे आसनार्थे पूजनार्थे गंधाक्षपुष्पाणं समर्पयामि। पुनः अक्षत पुष्प लीजिएगा हाथ में। कीर्ति भगवान का ध्यान आवाहन करेंगे। ओम भोज च मे सह च मे आत्मा च मे तनो च मे सर्व च मे परम च मे अंगानि च मे स्थीनि च मे परोपुंक च मे शरीराणि च मे आयुष च मे जरा च मे जनेन क्लवन्ताम। कीर्ति मुखाय नमः। ध्यानार्थे आवाहनार्थे आसनार्थे पूजनार्थे गंधाक्षपुष्पाणं समर्पयामि। पुनः अक्षत पुष्प लीजिएगा हाथ में। नागराज भगवान का ध्यान आवाहन करेंगे। ओम नमो सुदर्भेभ्यो जय के च पृथ्वी मनुजय अंतरिक्षे जय दिविदेभ्यः सर्वेभ्यो नमः। नागराजाय नमः। ध्यानार्थे आवाहनार्थे आसनार्थे पूजनार्थे गंधाक्षपुष्पाणं समर्पयामि। पुनः अक्षत पुष्प लीजिएगा हाथ में। असंख्यात रुद्र गणों का ध्यान का आवाहन करिएगा। ओम असंख्याता सहस्राणि जय रुद्रादि भूम्यां मादे खागुसहस्रयोजने वदन्वानि धन्वसि। असंख्यात रुद्रगणेभ्यो नमः। ध्यानार्थे आवाहनार्थे आसनार्थे पूजनार्थे गंधाक्षपुष्पाणं समर्पयामि। उपरांतर्गतेन हाथ कीजिएगा सभी लोग। भगवान भोलेनाथ से प्रार्थना करें, उनके गणों से प्रार्थना करें। हे भोलेनाथ भगवान सभी गण इस मिट्टी की पार्थिव शिवलिंग में आकर के विराजमान हो जाइएगा। स्वामिन् सर्व जगन्नाथ यावत् पूजा वसानकं तावत् त्वं प्रीति भावेन लिंगेस्मिन् सन्निधिं कुरु। प्रतिष्ठा कर दीजिए। अपने दोनों हाथ पराग से स्पर्श कर ले में भगवान भोलेनाथ से स्पर्श करें। ओम अस्यै प्राणा प्रतिष्ठन्तु अस्यै प्राणा शरन्तु च अस्यै देवत्वमर्चाय मामहेति जगर्षण। सुप्रतिष्ठिता वरदो भव स्वागतो वरदो भव। समलेश्वर बोलियो महापति महादेव की जय। उपरांतेन शुद्धोदक जल स्नानं। भगवान भोलेनाथ को शुद्ध जल से स्नान कराएं 4 बार। ओम पाद्योर्पाद्यं समर्पयामि, हस्तोदर्कं समर्पयामि, मुखे आचमनीयं समर्पयामि, सर्वांगे सुस्नानीयं जलं समर्पयामि। दूध से स्नान कराइएगा भगवान भोलेनाथ को। ओम पयः पृथिव्यां पय ओषधीकुपयो दिव्यन्तरिक्षे पयोदाः पयस्वतीः दिशः सन्तु मह्यं। शाम्ब सदाशिवाय नमः। पार्थिवेश्वराय नमो नमः। पयः स्नानं समर्पयामि। उपरान्तेन पुनः शुद्धोदक जल स्नानम् आचमनीयं जलं समर्पयामि। ओम इमं मे वरुणस्तुति हवमध्या च मृडया त्वामवश्युरः चके दधि स्नानं। दधि से स्नान कराइएगा भगवान भोलेनाथ को। ओम शाम्ब सदाशिवाय नमः। पार्थिवेश्वराय नमः। दधि स्नानं समर्पयामि। पुनः शुद्धोदक जल स्नानं समर्पयामि नमः। ओम पास्मै गायता नरः गोमानाय यन्तव्य विदेवान् यक्षते। शाम्ब सदाशिवाय नमः। दोदक स्नानं समर्पयामि नमो नमः। उपरान्तर्गतेन कृतस्नान स्नान कराइएगा। ओम घृतं मे च घृतमसयो नृते श्रीतो घृतं मश्यधाम अर्पदमा भयमादेशु स्वाहा घृतं ऋषभवतीयं। शाम्ब सदाशिवाय नमः। पार्थिवेश्वराय नमः। घृतस्नानं समर्पयामि। पुनः शुद्धोदक स्नानं आचमनीयं जलं समर्पयामि नमः। ओम इमं मे वरुणस्तुति हवमध्या च मृडया त्वामवश्युरा चके। उपरान्तर्गतेन मधुस्नानं। शहद से स्नान कराइएगा भगवान भोलेनाथ को। ओम मधुपातारिताय ते मधुक्षरन्ति सिन्धवः माध्वेनः सन्तोपधीः मधुरकमतोपसो मधुमत्पातिव कुङ्गरयः मधुद्यौरस्तुनः पिता मधुभाण्डो परस्परमधुमानतु सूर्यः माध्वीर्गावो भवन्तः। शाम्ब सदाशिवाय नमः। मधुस्नानं समर्पयामि। पुनः शुद्धोदक जलस्नानं समर्पयामि नमः। ओम सुतबालः सर्वसुतबालो मणिबालस्याश्विनः सेतः सेतः चोरसेवधाय वसुपदये उपरान्तर्गतेन सर्करा स्नानं। सकल से स्नान कराइए भगवान भोलेनाथ को। ओम अपागुणसयोरस्तम्भो ग्रहणमुत्तमप्रियाग्रहीतो सेन्द्रात्पाष्टं ग्रहणं मेकते यो निरन्द्रात्पाष्टतमं। शाम्ब सदाशिवाय नमो नमः। सर्करा स्नानं समर्पयामि। उपरान्तेन पुनः शुद्धोदक जल स्नानं समर्पयामि। पंचामृत से स्नान कराएं भगवान भोलेनाथ को। ओम पंचनद्यः सरस्वती विहन्ति स्रोतसः सरस्वती तु पंचधातो देवेद्भवत्सरिता। उपरान्तर्गतेन पुनः शुद्ध जल से स्नान करा दीजिएगा। ओम सुतबालः सर्वसुतबालो मणिबालस्याश्विनः वेदः वेदाचोरुणस्तीर्द्राय पुष्पते कर्णाजामाविक्तारोद्गारभूरूपाः पाजन्याः। उपरान्तेन गंधोदक स्नानं। चम्मच में थोड़ा जल लेकर के थोड़ा सा अष्टगंध चंदन लेकर के भगवान भोलेनाथ को स्नान करा दीजिएगा। ओम गंधर्वस्वावसो परिदधातु स्वस्यारिष्टै यजमानस्य परिधीरस्य रगणीरणपीडितः। शाम्ब सदाशिवाय नमः। पार्थिवेश्वराय नमः। गंधोदक स्नानं समर्पयामि। पुनः शुद्धोदक जल स्नानं समर्पयामि। पुनः शुद्ध जल से स्नान करा दीजिएगा। ओम सुतबालः सर्वसुतबालो मणिबालस्याश्विनः सेतः सेतः चोरुणस्तीर्द्राय पुष्पते कर्णाजामाविक्तारोद्गारभूरूपाः पाजन्याः। उपरान्तर्गतेन पित्रोदक स्नानं पितृ जल से भगवान को स्नान कराइएगा। ओम त्र्यंबकं यजामहे सुगन्धे पुष्टिवर्धनं उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् साम्बसदा शिवाय नमः। सुगंध द्रव्य स्नानं समर्पयामि। पुनः शुद्ध जल से स्नान करा दीजिएगा। ओम शुद्धवानः सर्वशुद्धवानो मणिमालस्यासिनः श्रेतः श्रेताजोर्णतेर्दाय कर्णाय अमृतारोद्रारोरूपा पार्जन्याः। परांतगतेन एक फूल में सब प्रकार के चंदन लगा करके अक्षत लेकर के भोलेनाथ भगवान के चरणों में अर्पित कर दीजिएगा। ओम गंधर्वस्वा विश्वावसो परिदधातु स्वस्याष्टै जयमानस परिरस्यार्विरटकीर्तितः साम्बसदा शिवाय नमो नमः। पार्श्वेश्वराय नमः। गंधाक्षरोष्पाणं समर्पयामि। धूप दीप का दर्शन बता दीजिएगा। धूप याग्रापयामि प्रत्यक्षकं दीपकं दर्शयामि। हाथ जोड़ लीजिएगा। हस्तौ प्रक्षालनं नैवेद्यं निवेदयामि। भगवान भोलेनाथ को नैवेद्य लगा दीजिएगा। ओम नाभ्यायासीदन्तरिक्षो श्रीष्णोऽस्योः संवृतः वचां ओम सहस्रोद्राता लोकान् कल्पयन्। या शूद्र दिखाइएगा। प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा। जलाचमनी कर दीजिएगा। ओम ब्रह्मणे नमः। मध्ये पाणिमुद्रा भूषणमत् प्रक्षालनं प्रक्षालनं आचमनीयं जलं समर्पयामि नमः। करोदुवर्तकं चंदनं समर्पयामि। अपने दोनों हाथों के नाम का उंगली में चंदन लगा करके चढ़ा दीजिएगा। ऋतुफलं तांबूलं समर्पयामि। द्रव्य दक्षिणा चढ़ा दीजिएगा। ओम जगत्तंजत प्रादानंजत भूतंजास दक्षिणाः तन्नर्वैश्वकर्मणः स्वर्देवे पुनो ददत द्रव्य दक्षिणायां समर्पयामि नमः। नमस्कारान् प्रार्थयेत। अक्षर करके भगवान भोलेनाथ से प्रार्थना करिएगा। ओम करचरण कृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा अपराधं विहितं विहितं वा सर्वमेतत् क्षमस्व। जय जय करुणाब्धे श्री महादेव शंभो। साम्ब सदा शिवाय नमः। पार्श्वेश्वराय नमः। प्रार्थना पूर्वक अनंत कोटि फल प्राप्त्यर्थं नमस्कारान् समर्पयामि। हस्ते जलमादाय एकाचमनी जल ले लीजिएगा। अनेन कृतेन पार्श्वेश्वर रुद्र देवता पूजन प्रियन्तान् नमः। साम्ब सदा शिवार्पणमस्तु। न्यासं कुर्यात्। ओम मनोज्योतिर्जगता महाजस्य बृहस्पतिर्यज्ञमन्दनो त्वरितज्ञगो संवन्दधातो स्वेदेवा सहिमादयन्तामों प्रतिष्ठा। पुरुषवर्ग न्यास करेंगे। माताएं सभी हाथ जोड़े हृदय से स्मरण करिएगा। ओम हृदयाय नमः। ओम अवोदगणिः समिराजनानां प्रदयेन मुवायते मुखा सम्मायुवाय प्रयामुज्यानाः प्रवानवः सतेना कमचों ससे। ओम मूर्धानन्द्यवो हर्तिं पृथिव्या वैश्वानरमतया जातमगिम्माकवगुं सम्राजमसृजनानामासन्नापात्रञ्जयन्त देवाः सखाय मकट। ओम मर्माणि ते प्रमणाख्याजामि सोमद्वाराजापतेनानुवस्तामावरोर्वरीयो वरुणस्ते क्रोधजन्तन्त्वानुदेवावन्तो कवचाय। ओम विश्वतचक्षुरुतविश्वतो मुखो विश्वतो बाहुरुतविश्वतस्वातो संबाहुयां धवलि संवरदे ध्यावा भूमि जयन देवया। ओम केतसाय मोकटो मानस्तो केतरे मानयाय कुमारो भोगमानो श्रीगुरुकामानो मानो वीरानो बधीरगुंतः सर्वस्वामय फटो। हाथ धो लीजिए। एक आचमनी जल लेकर के हाथ जोड़ लीजिएगा। भगवान भोलेनाथ का ध्यान करिएगा। ओम ध्यायेन महेशं रजतकर्णिभां चारुचन्द्रावतंसं रतनाकल्पोज्ज्वलाङ्गं वरशमरवरा भीतिहस्तं प्रसन्नं परमासीनं समन्तात् वसानां वृषभाद्यं विश्ववन्द्यं निखिलवैहरं पंचभद्रं त्रिनेत्रं उमापति महादेव की जय। आपके पास में जो अभिषेक पात्र है उसमें चंदन लगा दीजिएगा, अक्षत लगा दीजिएगा, एक पुष्प में लगा करके अभिषेक पात्र का पूजन कर दीजिएगा। ओम अभिषेक पात्राय नमः। गंधाक्षर पुष्पाणि समर्पयामि। तांबे के लोटे में दूध का प्रयोग ना करें। आपके पास में चांदी का पात्र हो या पीतल का पात्र हो या स्टील का पात्र हो, शिव भगवान भोलेनाथ का अभिषेक करिएगा। मन में सभी लोग भगवान भोलेनाथ का स्मरण करिएगा। अभिषेक प्रारंभ करेंगे। जलधार भगवान भोलेनाथ के ऊपर लगाइएगा। हरि ओम ओम भू ओम भुवा ओम स्वाहा नमस्ते रुद्रमन्यवतोतैकवे नमः बाहुयामुदते नमः जाते रुद्रशिवातनूरघोरा नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानास्रविद्यानामीश्वरः भूतानां ब्रह्माधिपतिः ब्रह्मणोऽधिपतिः ब्रह्म शिवो मे अस्तु सदा शिवं मां शिवो नामः शिशोदिते पिता। नमस्ते अस्तु मामाहिपुंसीः निवर्तयाम्यायुखेन्नाद्याय प्रजननाय राय श्लोकाय सुप्रियास्वाय सुवीर्याय ओम स्वानिदे सवितदुरितानि परासवजभरन्तन्यासवजोः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोपदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्शान्तिः सर्वगुण शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेति ओम सर्वे खाम्बये खवेदानागुणसोदसां सर्वे खामेवैनमेतद्वेदानागुणसेना विगच्छति। ओम शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्ट शान्तिर्भवतु सकल उपद्रव सुशान्तिर्भवतु अविघ्नमस्तु साम सदा शिवार्पणमस्तु। अमृताभिषेकः अमृताभिषेकं समर्पयामि। उमापति महादेव की जय। हस्ते जलमादाय एकाचमणि जल ले लीजिएगा सीधे हाथ में। अनेन कृतेन श्री भवानी शंकर महारुद्र देवताः अभिषेकप्रवणाः अभियन्तान् नमः सदा शिवार्पणमस्तु। न्यास करिएगा। ओम त्र्यंबकं हृदयाय नमः। यजामहे सरसी स्वाहा सुगन्धिं पुष्पभद्रं सिखाय पट उर्वारुकुण्डान् कवचाय हुं दत्तुर्मोक्षिणे तत्राय पट मामृतात् अस्त्राय पट। एकाचमन जल से हाथ धो लीजिएगा। हाथ जोड़ करके क्षमा प्रार्थना करें। ओम करचरण वा कायजं कर्मजं वा श्रवणेन वा मानसं वा अपराधं भेदमभेदं वा सर्वभेदं क्षमस्व। जय जय करुणाब्धे श्री महादेव शंभो उमापति महादेव की जय। उपरांतेन शुद्धोदकजलस्नानं भगवान भोलेनाथ को शुद्ध जल से स्नान कराइएगा। ओम शुद्धबालः सर्वशुद्धबालो मणिवास्यास्नाः सेतः सेना षोडशेषणाय सदाशिवाय नमः। शुद्धोदकजलस्नानं समर्पयामि। नमो नमः। वस्तु चावल के 108 दाने। ओम अक्षण्णमीमदं हरि काली तिल। ओम ह्रीं हयश्चमे जवाचमे माकाचमे तिलाचमे मुखाचमे खल्वाचमे प्रियङ्गवचमे लवचमे श्यामाकाचमे नीवाराचमे गोधूमाचमे मसूराचमे जतेन कलवन्ताम्। गेहूं के 21 दाने। ओम अन्नपते नशनोते। इथे अभिषेकानं पूर्ण ताट जे आहे ते पाण्यानं भरलं होतं, त्यामुळे मी काय केलेलं आहे, जे अभिषेकाचं पाणी आहे, जे पंचामृत वगैरे आहे ते सर्व दुसऱ्या पातेल्या ह्याच्यामध्ये पात्रामध्ये ओतून घेतलेलं आहे। आपके पास में जो आदि का दीपक रखा हुआ है उसे प्रज्वलित कर लीजिएगा। ओम जले ज्वाला थले ज्वाला ज्वाला परमर्तके त्रैलोक्य ज्वाला ज्वाला देवी नमोस्तुते। आरती प्रारंभ हो रही है। अपने अपने टीवी की आवाज़ तेज कर लें, मोबाइल की आवाज़ तेज कर लें। आरती ओम ज्वाला नमः पुष्पांजली करायची। प्रणाम कर लीजिएगा, अक्षत पुष्प रखिएगा हाथ में। भगवान भोलेनाथ से क्षमा प्रार्थना, खाली भगवान भोलेनाथ से क्षमा प्रार्थना करें। आज हमने आपका पूजा अभिषेक किया, इसमें किसी प्रकार की कोई कमी आई हो तो क्षमा करिएगा। ओम अपराध सहस्राणि क्रियन्ते हरणसमया दासो यमति मां मत्वा क्षम्यतां परमेश्वर। पापोऽहं पापकर्माहं पापात्मना पापसंभव त्राहि मां पार्वती नाथ सर्वपापहरो भव। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत्पूजितं मया देव परिपूर्णं तदस्तु मे। गतं दुःखं गतं पापं गतं दारिद्र्यमेव च आगता सुखसम्पत्तिः पुण्योऽहं तव दर्शनं। श्याम सदाशिवाय नमः। प्रार्थना पूर्वक अनन्तकोटि फल प्राप्त्यर्थं नमस्कारान् समर्पयामि। भगवान देवादित्य महादेव से सब झोली पसार प्रार्थना करें। हे शिव, हे करुणा सागर, हे आशुतोष, हे महाकाल राजा, हे कुबेर भंडारी, हे विश्वनाथ, हे सोमेश्वर, हे नागेश्वर, हे मल्लिकार्जुन, हे मेरे केदारेश्वर, ऐसी कृपा बना के रखना, हमारे घर में सुख समृद्धि वैभव लक्ष्मी सब प्रदान करना, दुख तकलीफ को दूर करना, कष्ट दूर करना। आपकी कृपा पूरे विश्व में, पूरे देश में, आपकी करुणा पूरे विश्व पर बनाकर रखना, सभी को अंधन लक्ष्मी वृद्धि करना, सुख समृद्धि देना, कार्य सिद्धि देना और सबके हृदय के मनोरथ पूर्ण करना। आज हमने पार्थिव शिवलिंग का पूजन किया है। बाबा, श्रावण के इस पवित्र अवसर पर हमने शिवरात्रि का जो पूजन प्रथम किया है, आप कृपा बनाए रखना, हमारे पर करुणा करना। आपकी पूजन सारे परिवार के साथ, सारे कुटुंब के साथ, सारे सारे कुटुंब और परिवार के साथ में, पूरे देशवासियों के साथ में इसी तरह से बाबा देवादिदेव महादेव सबके साथ मिलकर शिव पूजन करते रहें। ऐसी करुणा बनाकर रखना, अखंड सौभाग्य देना, समृद्धि देना, वैभव देना, यश देना। सबके झोली में जैसा आप और हम पूर्व से करते आए हैं कि किसी स्त्री की गोद खाली ना रहे और किसी पुरुष की जेब खाली ना रहे, ऐसी कृपा आपकी बनाकर रखना। सारे संपूर्ण विश्व का कल्याण करना, सबके अंदर भंडार करना। हर हर महादेव। श्री शिवाय नमस्तुभ्यम का जाप 2 मिनट का, उसके बाद में फिर बाबा का विसर्जन 20 मिनट करेंगे। श्री शिवाय नमः। पंचाक्षर षडाक्षर मंत्र का जाप। ओम नमः शिवाय। ओम नमः शिवाय। हर हर भोले नमः शिवाय। नमः शिवाय। ओम नमः शिवाय। हर हर भोले नमः शिवाय। नमः शिवाय। ओम नमः शिवाय। हर हर भोले नमः शिवाय। नमः शिवाय। ओम नमः शिवाय। हर हर भोले नमः शिवाय। नमः शिवाय। ओम नमः शिवाय। हर हर भोले नमः शिवाय। नमः शिवाय। ओम नमः शिवाय। हर हर भोले नमः शिवाय। भगवान देवदेव महादेव से प्रार्थना करते हुए विसर्जन की ओर चलते हैं। बाबा देवदेव महादेव आप सभी को श्रावण शिवरात्रि की बहुत बहुत बधाई। विसर्जन की ओर अभी विसर्जन को दर्शन करेंगे। अपने नजदीक के भाव से उत्साह के साथ में बाबा देवदेव महादेव का विसर्जन कोई पात्र में, कोई जो भी पात्र हो आपके पास, जो जलाशय हो नजदीक में वहाँ, या कोई पात्र के अंदर आप उसका विसर्जन बड़े भाव के साथ में घर के बाहर कोई पात्र रखकर उसमें पानी भरकर बाबा का विसर्जन बड़े भाव से करेंगे। श्री शिवाय बाएं हाथ में रखिएगा, सीधे हाथ से भगवान के ऊपर दो दो अक्षर चढ़ाते जाएंगे। ओम यान्तु देवगणा सर्वे पूजा मादाय मामिकी इष्टकामार्थ सिद्ध्यर्थं पुनरागमनाय च गच्छ गच्छ स्वस्य स्थाने परमेश्वर इष्टकामार्थ सिद्ध्यर्थं पुनरागमनाय च। प्रार्थना दीजिएगा भगवान की जिस आसन पर विराजमान है उसको थोड़ा सा हिला दीजिएगा। और ओम महेश्वरश्चैव शूलपाणि पिनाकधृक् शिवः पशुपतिश्चैव महादेव विसर्जनं कैलासवासीश्वर कैलास गच्छता पुनरावर्तिका। महादेव की जय, हर हर महादेव। धर्म की जय, धर्म का नारियों में विश्व का कल्याण हो, माता की जय। भारत कलर नाही त्याच्यामुळे हे आलं नाही रंग कशामध्ये नाही एकच एकच घाण खाल्ला केलं ते ना बरोबर एक तास गेली ना लई मोठे हे होती काय नंतर मामीला फोन करू आपण बोला ना नाही ना अशा परत टाकते नाही टाक कुंकडे उचल कसं झालं पुनरागमनाय च पुनरागमनाय च हात धुतलाय बघा हिनी बरोबर.